भगिने च नमो बिल्मिने च कवचिने च नमो पर्मिने च परुधिने च नमः श्रुताय च श्रुतसेनाय च नमो द्वन्द्वभ्याय च हनन्याय च नमो धृताय च प्रमुसाय च चतुर्दिमते खमकराय च विले च नमः स्वायुधाय च सुधन्वने च नमः जुत्याय च पद्याय च नमः कव्याय च नित्याय च नमः कुल्याय च सस्याय च नमो नादेयाय च वैसन्ताय च नमः कुप्याय च वाक्याय च नमो वीर्याय च तप्याय च नमो भक्त्याय च चतुर्याय च नमो वाक्याय च वाक्याय च नमो वाक्याय च रेक्म्याय च नमो वासुदेवाय च वासुदेवाय च नमः सोमाय च रुद्राय च नमः स्कन्दाय च राय च नमः संगवे च मधुमताय च नमः उग्राय च भीमाय च नमो ग्रीवाय च दूरे पदाय च नमो हन्त्रे च हनीयसे च नमो सिद्धो हरिके सिद्धो नमस्तराय नमः संवराय च मयोभवाय च नमः संवराय च मयस्कराय च नमः शिवाय च शिवतराय च भाज्याय च भाज्याय च नमः प्रतरणाय च तरणाय च मतीर्थाय च कुल्याय च नमः सत्याय च पुण्याय च नमः सिकर्याय च प्रभयाय च